वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। ह्यस्तनस्य कक्षायाम् अस्माभिः अधीतं यत् दिलीपः स्वपत्न्या सह वसिष्ठाश्रमं प्राप्नोति। वसिष्ठाश्रमं यदा प्राप्नोति तदा पूजा इत्यादिकम् अन्यैः मुनिभिः क्रियते, किन्तु तद् अनन्तरं वसिष्ठः राजा दिलीपः किं पश्यति, वसिष्ठस्य दर्शनं करोति। कीदृशं दर्शनं करोति इत्यादिकं वर्णनम् अस्माभिः यस्तनकक्षायाम् अधीतं, तस्य पुनः संक्षेपेण वयं दर्शनं कृत्वा अग्रे सरामः। अयम् एकः श्लोकः आसीत्। आश्रमयतिभिः दिलीप अरुन्धति न किं सुदक्षिणायाः स्वागतं क्रियते। तस्मै सभ्याः सभार्याय गोप्त्रे गुप्ततमेन्द्रियाः अर्हणाम् अर्हते चक्रुः मुनयः नये चक्षुषे। मुनयः आश्रममुनयः सभ्याः गुप्ततमेन्द्रियाः मुनयः तस्मै दिलीपाय, कीदृशाय दिलीपाय, सभार्याय, वन हिज विथ वाइफ, गोप्त्र वन हु इज अ प्रोटेक्टर, अर्हणाम अर्हते वन हु इज एलिजिबल और वर्थी प्रेजवर्थी, तस्य पूजां चक्रुः नये चक्षुषे। नये चक्षुषे मीन्स न्यायज्ञः इति वक्तुं शक्यते, अथवा नीतिशास्त्रज्ञः, नीतिज्ञः। तस्मै दिलीपाय अर्हणां नाम पूजां चक्रुः, ते पूजितवन्तः इत्यर्थः, सरलः वर्तते। ततः किम् अभूत्, यदा वसिष्ठः साक्षात् वसिष्ठदर्शनं न कृतं दिलीपेन एतावता, प्रथम आश्रमप्रवेशद्वारे तु मुनयः सन्ति। मुनयः अनयोः स्वागतं कृतवन्तः। तदनन्तरं ते किञ्चित् अग्रे श्रुतवन्तः। अग्रे श्रुत्वा किं दृष्टवन्तः, तपोनिधिं दृष्टवन्तः। कीदृशं तपोनिधिं, सायंकाले सायन्तनस्य अन्ते, विधेः अन्ते, वस्तुतः सायन्तनस्य विधेः अन्ते, सायंकालीन या विधि भवति संध्यादि, तस्य अन्ते राजा दिलीपः तपोनिधिं ददर्श, दृष्टवान्। He saw Vasishtha. How he was sitting along with his wife Arundhati. Like what? Yatha havirbhujah agnihi swahaya iva. यथा अग्निना सह स्वाहा भवति, स्वाहा नामक पत्नी भवति, तद्वत् वसिष्ठः स्वपत्न्या सह उपविष्टः आसीत् इति अर्थः दृष्टः। Then thereafter what they did, तयोः जगृहतुः पादान् राजा राज्ञी च मागधी तौ गुरुपत्नी च प्रीत्या प्रतिननन्दतुः। नाम किं, यदा दिलीपः सुदक्षिणा च वसिष्ठ अरुन्धत्योः दर्शनं कृतवन्तः, तदा तत्र गत्वा समीपे गत्वा पादान् जगृहतुः, नाम ते पादं गृह्णीतवन्तः, पादान् गृह्णीतवन्तः। ततः यस्य पादाः गृहीताः ते वसिष्ठ अरुन्धत्योः प्रतिननन्दतुः, तौ उन दोनों को उन्होंने प्रसन्न किया, ऐसा अर्थ देखा हमने। उसके बाद तमातिथ्य क्रियाशील शांत रतक्षोभ परिश्रमम, बृहत् शब्दः वर्तते। तमातिथ्य क्रिया शांत रतक्षोभ परिश्रमम पप्रच्छ कुशलं राज्ये राज्याश्रम मुनिं मुनिः। समीचीनः अयं श्लोकः पुनः। मुनिः कुशलं पप्रच्छ, क्षम्यतामः, मुनिः कुशलं पप्रच्छ। कस्मिन् विषये पप्रच्छ, राज्ये। अयं प्रश्नः अतीव महत्वपूर्णः। राज्ये कुशलम् अस्ति वा इति प्रश्नः। किन्तु अस्मिन् प्रश्ने महान् अर्थः तत्र अस्ति।
तत्र एकम् एकम् अङ्गं राज्यस्य द्रष्टव्यं भवति। राज्यं नाम प्रदेशः एव न, राज्यं नाम यत्र स्वामी भवति, यत्र अमात्यः भवति, यत्र कोशः भवति, यत्र दण्डः भवति, यत्र दुर्गः भवति, एतत् सर्वं सप्त अङ्गानि तस्य राज्यस्य उच्यन्ते। नाम यदा अयं प्रश्नः कृतः तदा केवलं प्रदेशविषये नास्ति, सर्वं कथं प्रचलति, सर्वे मन्त्रिणः भवतः शृण्वन्ति वा, यत् उच्यते त्वया तत् सर्वं कुर्वन्ति वा, अयम् एकः प्रश्नः। भवतः दुर्गः समीचीनः वर्तते वा, राज्यसीमा सुरक्षिता वा, अयम् अपरः प्रश्नः। पुनः राज्यशासनं कुर्मश्चेत् क्रियते चेत् तस्य कृते धनमपि आवश्यकं। कोशः कीदृशः वर्तते, कोशे धनम् अस्ति वा सम्यक्, अथवा किमपि शत्रुं पराजय्य किमपि धनम् आनेतव्यम् इत्यादिकं किमपि वर्तते वा, अथवा दुर्गम् अभूत् खलु, कोशः अभूत्, मित्रराज्यानि कथं सन्ति, एतादृशानि सर्वाणि एतादृशाः सर्वेपि प्रश्नाः वसिष्ठेन पृच्छन्ते। कुशलं पप्रच्छ इत्यनेन एतत् सर्वम् अवगन्तव्यम्। अयं प्रश्नः अस्ति इति कृत्वा उत्तरमपि सः कथं ददाति, सः तु विशिष्टः। अधुना पश्यन्तु दिलीपस्य वैशिष्ट्यम्। अथाथर्वनिधेस्तस्य विजितारिपुरः पुरः अर्थ्यामर्थपतिर्वाचम् आददेव ततां वरः, आददेव दतां वरः। अथ अनन्तरम्, अथ नाम किं, यदा वसिष्ठः पृष्टवान्, कुलगुरु वसिष्ठः पृष्टवान् कुशलमस्ति वा, तदा विजित अरिपुरः, सरलं वाक्यं वर्तते। विजितः जीतः, जिता हुआ, किं अरि नाम शत्रु, पुरः नाम किं नगरी, प्रदेशं, नगरं, येन नगरं शत्रूणां राज्यं जीतं, पुरं जीतं, सः पुरुषः भविष्यति विजितारिपुरः, नामकः राजा दिलीपः। इतोपि सः कीदृशः वर्तते, वदतां वरः, one who is eloquent person among men, eloquent, sorry, not eloquent, eloquent men, one who is foremost among eloquent men. That is how Kale says. Okay, वदतां वचः नाम किं, वदतां वरः नाम किं, one who is great among what is another Sanskrit word for that, who is good speaker in sabha, sabhyah shabdah we can use. Vadatam varah nama sabhyah, one who speaks nicely in sabha. Vadatam varah arthapatihi, अर्थपतिः नाम धनपतिः इति। अथर्वनिदेः तस्य अग्रे अर्थ्यां वाचं किमस्ति अग्रे, आददे, he spoke, what he spoke, वाचं, कीदृशीं वाचं, अर्थ्यां, meaningful sentences he spoke, in front of whom, उच्यते अथर्व निधेः वसिष्ठस्य पुरतः। वसिष्ठः कीदृशः अस्ति, अथर्वनिधिः वर्तते। तस्य अथर्वनिधेः पुरतः राजा दिलीपः उवाच, वचनम् आददे, उवाच इति अर्थः, उक्तवान इति अर्थः। तो सरल अर्थ ऐसा हो जाएगा, राजा दिलीप जिन्होंने अपने सारे शत्रुओं के पुरों को जीत लिया है, शत्रुओं को जीत लिया है, जो अर्थपति है, धनवान भी है, ऐसे राजा ने, जो बोलने वाले में अच्छे वक्ता भी है, वक्ता दश सहस्रेषु, अच्छे वक्ता भी हैं, ऐसे राजा दिलीप ने, ऐसे राजा दिलीप अथर्वनिधि के सामने, नाम वशिष्ठ जी के सामने, अर्थ्याम वाचम आददे, मीनिंगफुल लैंग्वेज उन्होंने बोला, राजा दिलीप ने, ऐसा शॉर्ट में अर्थ।
ठीक है। अथ अथ नाम किं? प्रश्नानन्तरं कः प्रश्नः आसीत्? राज्ये कुशलम् अस्ति वा? अयं प्रश्नः। अधुना तत् प्रश्नानन्तरम् उत्तरं दातव्यम् इति कृत्वा अथ सः दिलीपः कीदृशः वर्तते? विजितारिपुरः, विजित शत्रुनगरः इति दीयते। येन शत्रूणां नगरं जीतं सः। वदतां, वदतां नाम यः वदति सः वदः। वदः नाम वक्ता इति अर्थः भवति। अपरः तत्र कृदन्तप्रत्ययः वर्तते। वदतां वक्तॄणां वरः श्रेष्ठः। वरः इत्यस्य अर्थः श्रेष्ठः भवति। Vadatam, you got cut off. Vadatam, can you please repeat what Vadatam was? One who is speaker. Vadatam, Vaktrunam Sreshtah. Among all speakers, he is a great speaker. Now, I don't know how to use that superlative with this sentence. He is a superior. He is a great speaker among speakers. Is it correct? सुपरलेटिव ना, तो जो बहुत लोगों में जब गणना की जाती है तो सुपरलेटिव डिग्री यूज होती है। अत्रापि तथैव वक्तॄणामिति षष्ठी विभक्ति कृता, सप्तमी अपि कर्तुं शक्यते। षष्ठी किमर्थं कृता? उच्यते यतश्च निर्धारणम् इदं सूत्रम् अधीतम्। यदि बहुषु जनेषु निर्धारणं क्रियते कश्चन एकस्य चेत् षष्ठी विभक्ति अपि कर्तुं शक्या, सप्तमी अपि कर्तुं शक्या। अयं नियमः दृष्टः। वक्तृषु श्रेष्ठः इति अपि वक्तुं पारयामः, अथवा वक्तॄणां वदतां श्रेष्ठः इति अपि साधुप्रयोगः। अर्थपतिः राज अथर्वणः, अथर्ववेदस्य निधेः। अर्थपति इति सरलः शब्दः इति कृत्वा तत्र विवरणं न दत्तं। पतिः स्वामी, अर्थस्वामी, धनस्वामी, धनालुः, अर्थालुः इति कर्तुं शक्यते। वन हू इज वेल्थी पर्सन। कस्य पुरतः उक्तवान्? राज अथर्ववेदस्य निधेः। निधिः नाम ट्रेजर। वन हू इज अ ट्रेजर ऑफ अथर्वण नाम अथर्ववेद। वन हू नोज अथर्ववेद वेरी वेल, that is called अथर्वनिधि। अथर्वनिधेः तस्य पुरतः, मुनेः पुरतः। So this is the adjective for Vashishta, Kulguru Vashishta. Okay, he knows Atharvaveda. Why particularly Atharvaveda? We'll explain after this Mallinathistika. तस्य मुनेः पुरः, मुनेः पुरतः अग्रे, पुरः इत्यस्य अग्रे इति अर्थः। अत्र विजितारिपुरः इत्यत्र पुरः इत्यस्य अर्थः नगरं, किन्तु अत्र यः पुरः शब्द वर्तते अत्र तु अग्रे इति अर्थः कर्तव्यः। श्लोके तु तथा अस्ति खलु, एकस्मिन् विजितारिपुरः नगरं, पुरः अपरः पुरः शब्दस्य अग्रे इति अर्थः। अग्रे अर्थ्याम्, अर्थात अनपेताम्, अर्थात अनपेताम् नाम मीनिंगफुल लैंग्वेज। ओके, वचनम अथवा वाचम अथवा वाणीम आददे, वक्तुम उपक्रांतवान्, he started speaking। अधुना किंचित सः अथर्ववेदी आसीत् इति उक्तवान् खलु कालिदासः। अथर्ववेदं सम्यक् जानाति इति अथर्वज्ञः वशिष्ठः वर्तते। तस्य विषये अथर्वनिधेः इत्यनेन पुरोहितकृत्याभिज्ञत्वात् तत्कर्मनिर्वाहकत्वेन मुनेः अस्ति इति सूच्यते। अधुना प्रशंसां करोति राजा दिलीपः by saying अथर्व। Why? In ancient time, Atharva Veda was not actually counted into 3 Vedas, because it is considered that Atharva Veda is not separate Veda. All mantras etc. are taken from 3 Rigveda, Yajurveda and Samaveda, and collection of these mantras is called Atharva Veda. So some selected mantras are taken from Rigveda, Yajurveda, Samaveda, and collection of that is called Atharva Veda. And
why they used to learn Atharva Veda, there used to be two things, Atharva and Angirasa. These are two parts of that. Atharva means those mantras who are used, which are used for prosperity, etc. And another Angirasa, there is another part of that which are used to do Jarana Marana Kriya. तो ये दोनों को भी वशिष्ठ जी अच्छी तरह से जानते थे, है ना। अथर्व पाठ को भी अभी वो और अंगिरस पाठ को भी वो अच्छी तरीके से जानते थे। तो जब जब जरूरत पड़ती थी, यदि कुछ अच्छा करना है तो कुछ अथर्वन का करिएगा, पाठ यूज करिएगा। यदि किसी शत्रु को दूर से ही परास्त करना है तो उसके लिए हम जारन मारन यूज कर सकते हैं। अब वो करते थे या नहीं हमें पता नहीं, लेकिन जो जानता है अथर्वन मतलब अच्छे पाठ को भी जानता है और अजारण मारण विद्या को भी जो जानता है, ऐसे वशिष्ठ। Is that like some kind of a magic kind of a thing? Magic, yeah, that's how we can say. If I want to kill my enemy, I can sit here and I will do anything. Means I will kill him through mantras. That kind of vidya is there in Atharva Veda, right? So he used to know that. That's how Dilipa is saying, oh Vashishta ji, you know everything, so now let's do good for me. तो अगला प्रश्न उनका वही आने वाला है, लेकिन उनके लिए वो अच्छे से प्रशंसा कर रहे हैं अभी फिलहाल, ठीक है। हाँ, पुरोहितस्य तत्कार्यमेव भवति स्म। पुरोहितस्य उनकी रिस्पॉन्सिबिलिटीज वैसी रहती थी कि राजा को जो चाहिए, राजा का अच्छा हो, राजा के साथ साथ राज्य का भी अच्छा हो, इसके लिए पुरोहित की टू रिस्पॉन्सिबिलिटीज होती थी। एक तो राज्य का रक्षण करना और दूसरा राजा को मंत्रणा करना। त्रय्यांच दंडनित्यांच कुशलः स्यात् पुरोहितः। त्रयी विद्या वर्तते खलु, तेषां त्रय्यां नाम वेदेषु तथा अन्वीक्षिकी इत्यादिकं या विद्या वर्तते, तस्यां विद्यायां सः कुशलः भवेत्। दंडनित्याम् अपि पुरोहितः कुशलः भवेत्। यदि पुरोहितः कुशलः वर्तते चेत् राजा अपि कुशलः भवति। अथर्वविहितं कुर्यात् नित्यं शान्तिकपौष्टिकम्। अथर्ववेदेन यद् विहितं भवति सः राजपुरोहितः तत्सर्वं कुर्यात्, येन राज्यस्य शांति भवेत्, पौष्टिकम भवेत्, नाम राज्यस्य पोषणम भवेत्। तो पुरोहित का वो जॉब होता था यज्ञ करना, राज्य के लिए जो जो ठीक लगे वो सारा कार्य करना पुरोहित का काम होता था, राजपुरोहित का। तो वशिष्ठ जी राजपुरोहित है अभी, वो क्या क्या करते हैं इसका वर्णन अभी आएगा। देखो दिलीप जी कैसे प्रशंसा कर रहे हैं। उपपन्नम ननु शिवम सप्तस्वंगेषु यस्य मे दैवीनां मानुषीणांच प्रतिहर्ता त्वमापदां। सरलः श्लोकः वर्तते, बहु साधु। किं पृष्टमासीत् वशिष्ठेन, सर्वं कुशलमस्ति न वा इति प्रश्नः आसीत्। अधुना दिलीपः वदति किमर्थं कुशलं न भविष्यति, भवान् तु आपदां प्रतिहर्ता अस्ति खलु अस्माकं। दैवीनां मानुषीणां च आपदां त्वं प्रतिहर्ता असि भवान् इति कृत्वा कथं ननु शिवं न भविष्यति इति तत् उत्तरं प्रदास्यति। कथम् अस्ति अन्वयेन पश्यामः। सप्तसु अंगेषु, प्रश्नः कः आसीत्, राज्ये कुशलम् अस्ति न वा इति प्रश्नः। राज्यं नाम किम् उच्यते, सप्तांगानि भवन्ति, सप्तांगयुक्तं राज्यम् इति श्लोकः अस्माभिः ह्यस्तने पठितः। राज्यं नाम किमपि एकं न, यत्र राजा, यत्र अमात्य, दुर्ग, एतत् सर्वं भवति, सप्त अंगानि भवन्ति, तत् राज्यम् इति उच्यते। तदेव प्रतिपाद्यते दिलीपेन। सप्तसु अंगेषु शिवम् उपपन्नं ननु, ननु न्यूनम्, इंडीड सप्तसु अंगेषु शिवम् उपपन्नम् अस्ति। सिंस यस्य मे दैवीनां मानुषीणां आपदां त्वं प्रतिहर्ता असि।
Tvam pratiharta, you are the destroyer, you are the remover, or of what? Apadam. Apadam sankat. Durgani. Tasam apadam tvam pratihartasi, you are the destroyer of calamity. Which kind of calamity? Manushinam, Daivinam cha. There are two kinds of calamities now. One is Manushi, another is Daivi. No need to explain that, you know, right? There are three kinds of dukkha: Adhyatmik, Adibhautik, Adidaivik, etc. So these are included in that, and Mallinath is going to explain. So now let's see his commentary. Saralartha is, Dileepa is responding or replying him, saying that, O Raja, O Kulguru Vasishtha, Bhavan Pratiharta asi. You are the destroyer, you are the remover of what? Apadam. So now see, viparita way we will go. Pratiharta asi, tvam pratiharsa asi. Kasam pratiharta? Apadam pratiharta. Kidrushinaam apadanam, apadam pratiharta. षष्ठी विभक्ति है आपदाम. मानुषीनाम दैवीनाम च. मानुषी आपदा तथा दैवी आपत. कस्य मे. क्षम्यताम्. आपद is like similar to Bhagavat. हाँ हाँ, आपत इति शब्दः आपदाम भगवताम तद्वत्. हाँ, मानुषीम, एक निमेष. हाँ, आपदाम षष्ठी विभक्ति बहुवचनं खलु. हाँ, षष्ठी एव, संकटम एव. ओके. मे दैवीनां मानुषीणाम् आपदां त्वं प्रतिहर्ता असि इति कृत्वा सप्तसु अपि अंगेषु शिवं नाम सुखम उपपन्नम अस्ति. तत्र किमपि दुर्गम नास्ति, आपत् नास्ति इति अर्थः. सर्वं साधु वर्तते इति एकम् उत्तरम्. इतोपि बहूनि उत्तराणि आगमिष्यन्ति. हाँ, हे गुरो, सप्तसु अंगेषु, सप्त अंगानि कानि? स्वामी अमात्यादिषु, स्वामी आमात्य इत्यादिषु. कानि तानि सप्तांगानि? स्वामी, आमात्य, सुहृत्, कोश, राष्ट्र, दुर्ग, बल. जातानि सप्तांगानि. स्वामी नाम राजा, अमात्य नाम मंत्रिणः, सुहृत् नाम मित्रं, कोश नाम ट्रेजर, राष्ट्रम नाम प्रदेशः, दुर्गम नाम द बॉर्डर और फोर्ट, एंड बलम नाम सेना. दीज आर सप्तंगज इति अमरः. शिवम नाम किम? कुशलम. प्रश्नः कः? राज्य कुशलम अस्ति वा? उच्यते शिवम उपपन्नम. शिवम वर्तते, साधु वर्तते, कुशलम वर्तते इति अर्थः. निश्चयेन नूनम इत्यस्य इंडीड इति. यस्य मे मम ननु इति अवधारणे अर्थे अत्र उपयुक्तः. तस्य ननु इत्यस्यापि प्रश्नार्थक, भवतः भोजनं क्रियते ननु इति प्रश्नार्थक वाक्य, किंतु अवधारणे नूनम शिवम उपपन्नम इति अवधारणा. इंडीड, इन दिस मीनिंग इट इज टेकन. ननु हैज प्रश्न, अवधारणा, अनुज्ञा, अनुनय, मंत्रणा इत्यस्मिन् अर्थे ननु इत्यस्य प्रयोगः भवति. अस्तु. कथं कथम उपपन्नं शिवम? तस्य कृते अहमेव कार्यं करोमि वा? न न न, अहं किमपि न करोमि, किन्तु भवतः आशीर्वादात् एव सर्वाणि कार्याणि समीचीनानि भवन्ति. अधुना गुरोः प्रशंसा पश्यन्तु कथं करोति. यस्य मे दैवीनां नाम देवेभ्यः आगतानां, देवेभ्यः कानि कानि संकटानि आगच्छन्ति? उच्यते दुर्भिक्षादीनां, दुर्भिक्ष एक्सेट्रा एक्सेट्रा एक्सेट्रा. So what is durbiksha etc.? So he is going to explain in next few lines, so we will skip this part here. Manushinam, manushinam नाम किम? मनुष्येभ्यः आगतानाम्. अत्र टाइपो वर्तते, अत्र अनुस्वारः नाम इत्यस्य उपरि भवेत्. आगतानां मनुष्येभ्यः काः आपदः आगच्छन्ति? उच्यन्ते चौर
भय एक्सेट्रा एक्सेट्रा. Again it is going to be explained. उभयत्रापि ततः आगतः इति अण् प्रत्यय उपयुक्त. अस्तु. आपदां नाम व्यसनानां संकटानां त्वं गुरु वशिष्ठः प्रतिहर्ता नाम वारयिता अस्ति. यू आर द रिमूवर. एतावत् श्लोकार्धः उच्यते. अधुना दैवी मानुषी आपद्द्वयं तत्र उक्तं. दैवी किं मानुषी किं तस्मिन् विषये उच्यते. कामन्दकशास्त्रं वर्तते. ततः उच्यते हुताशनः नाम अग्निः. अग्निः मनुष्येन नानीयते, देवेभ्यः आयाति. जलम् अतीव वर्षा भवति, अतीव जलं भवति, तदपि. व्याधिः, व्याधिः अपि नाम निसर्गकोपात् निसर्गादेव आगच्छति. दुर्भिक्षम् अपि दैवी आपद् वर्तते. व्याधि दुर्भिक्षं नाम यत्र खादितुं भक्षितुम् अन्नमेव न इति. मरणं कोरोना इत्यस्य उदाहरणं दैवी आपत् इति. तथा इति पंचविधं दैवम्. इति पंचविधं दैवम् अत्र कॉमा. मानुषं व्यसनं ततः. ततः अनन्तरं मानुषं व्यसनं किं, मानुषं सङ्कटं किम्. आयुक्तकेभ्यः चौरेभ्यः परेभ्यः राज्यवल्लभात् पृथ्वीपतिलोभाच्च नराणां पंचधा मतम्. देयर आर 5 kinds of मानुषी आपत्. फर्स्ट वन, आयुक्तकेभ्यः चोरेभ्यः. आयुक्तः, those are the servant of king. They are also dangerous. If you anukul for them, they will help you. If you go opposite to them, they will destroy you. Ayukta, police, etc. So be careful about police also. Chorebhyah, obviously chora means chorahi. So it is famous. Parah, parah aparah. परेभ्यः राजवल्लभात्. राजा अपि तथा भवति. राज्ञः अधिकं सामीप्यं नावशिष्यते, न अपेक्षते. राजा से अधिक परिचय भी नहीं होना चाहिए. बहुत ज़्यादा परिचय, अति परिचयात् अवज्ञा भवति खलु, तद्वद् भवति. पृथ्वीपतिलोभात् इति पंचधा नराणां मानुषी आपत् मतं वर्तते. अस्तु, श्लोकद्वयमेव कर्तुं पारयामः. तत्र मानुष आपत् प्रतिकारम् आह. अधुना पुनः सर्वं भवान् एव करोति इति चिन्तनं दिलीपः वदति. तव मन्त्रकृतो मन्त्रैर्दूरात् प्रशमितारिभिः प्रत्यादिश्यन्त इव मे दृष्टलक्षभिदशराः. वस्तुतः मम शत्रूणां पराजयः भवान् एव करोति. मम शराः निष्फलाः एव. कस्मात् तस्य समीचीनम् अत्र उच्यते. पश्यन्तु, अन्वयः. दूरात् प्रशमित अरिभिः मन्त्रकृतः तव मन्त्रैः. वस्तुतः भवान् मन्त्रकृतः वर्तते, मन्त्रकृत् वर्तते खलु. मन्त्रं करोति इति मन्त्रकृत्. शास्त्रं करोति इति शास्त्रकृत्. अस्माभिः शास्त्रकृत् इति शब्दः भगवान् आचार्याणां कृते उपयुज्यते, शङ्कराचार्याणां कृते. तथैव मन्त्रकृत्, यः मन्त्राणां कर्ता वर्तते सः मन्त्रकृत्. तस्य मन्त्रकृतः षष्ठी विभक्ति. तव मन्त्रकृतः तव मन्त्रैः. कीदृशैः मन्त्रैः? प्रशमित अरिभिः. यैः मन्त्रैः दूरात् अरिणां प्रशमनं क्रियते, प्रशमनं क्रियते. अरिणां नाशः वा अरिणां शान्तिः क्रियते इत्यर्थः. यदा भवान् मन्त्रैः तान् प्रशमति, तद् अनन्तरं कदाचित् अहं शरानपि क्षिपामि, ते क्षीराः निष्फलाः जाताः अथवा निष्फलाः भवन्ति. कस्मात्? सांप को किसी और ने मार डाला और बाद में जाकर के यदि मैं उसको मारता हूँ तो उसका श्रेय थोड़ी ना मुझे लेना चाहिए, क्योंकि उसको तो किसी और ने ही मार डाला. वैसे राजा दिलीप यहाँ कहते हैं कि आप मेरे सारे शत्रुओं को आपने पहले से ही दूर से ही अपने मंत्रो शक्ति के द्वारा उनको परास्त कर दिया. और यदि कोई आता है और उनके ऊपर यदि मैं बाण चलाता हूँ तो वो बाण मेरे निष्फल ही है.
यद्यपि वो मैं उनको मारता हूँ लेकिन वो पहले से मर चुके हैं। ऐसा उन्होंने थोड़ा सा प्रशंसा वचन करने के लिए ऐसे वाक्य बोले हैं। दृष्ट लक्ष्यविदः अधुना किंचित वैशिष्ट्यं वर्तते। वसिष्ठः दूरात् अरिणां मारणं कर्तुम् अर्हति, कस्मात् मंत्रशक्ति वर्तते इति एकः अर्थः। अहं किं करोमि, यत् लक्ष्यं दृष्टं वर्तते तत् दृष्टलक्ष्यम् अहं बाणैः अथवा शरैः भेदितुम् अर्हामि। जो मुझे दिखाई देते हैं ना, उन शत्रु को ही मैं मार सकता हूँ। लेकिन आपके मंत्र शक्ति के द्वारा आप ऐसे शत्रु को मार सकते हैं जो आप यहाँ से, मतलब जो हमें प्रत्यक्ष नहीं है, परोक्ष जो शत्रु है जो हमें दिखाई नहीं दे रहा है, उसको भी आप मार सकते हो मंत्र शक्ति से। ऐसा एक अर्थ करेंगे। दूसरा अर्थ और कर सकते हैं कि जो मैं आपसे सीखा हूँ, धनुर्विद्या हो, हाँ, वो उन मंत्रों के द्वारा मैं यदि शस्त्र चलाता हूँ तो वो सारा का सारा श्रेय आपका है, मेरा नहीं। तो आप ही मेरे मानुषी जो विपत है उसका निवारण कर रहे। मानुषी विपत क्या बताई गई, शत्रुओं का आक्रमण। तो आप मेरे शत्रुओं को पहले से नष्ट कर रहे हैं, इसलिए मेरे राज्य में कुशल तो होगा ही होगा, ऐसा उनका तात्पर्य है। किम वदति मल्लिनाथः। दूरात् परोक्षे एव नाम यत् प्रत्यक्षं नास्ति तान् शत्रुन् अपि भवान् निरस्तं करोति इति। प्रशमित अरिभिः अस्य अर्थः दृष्टः। मंत्रैः प्रशमित अरिभिः नाम मंत्रैः अरिणामपि प्रशमनं कृतं तादृशैः मंत्रैः। प्रशमित अरिभिः इति विशेषणम्, एडजेक्टिव ऑफ मंत्र। ओके, मंत्रान् कृतवान् इति मंत्रकृत। ओके, सुकर्म पाप मंत्र पुण्येषु कृञ् प्रत्ययेन क्विप् प्रत्ययः आनीयते। मंत्र इत्यस्मात् शब्दात् कृञ् प्रत्ययः तथा कृञ् धातोः क्विप् प्रत्ययः भवति। क्विप् प्रत्ययस्य सर्वापहारः लोपः भवति, अवशिष्यते मंत्रकृत्। ह्रस्वस्य प्रतिकृति तुक् इत्यनेन तुगागमः क्रियते, कृत् इति पदम् अवशिष्यते। मंत्र इति शब्दः डुक्रुञ् करोति धातु, तस्मात् धातोः क्विप् प्रत्ययः भवति। मंत्र कृ क्विप्, क्विप् प्रत्ययस्य सर्वापहारः लोपः भवति, अवशिष्यते मंत्र कृ। ततः ह्रस्वः कृ इति शब्दः वर्तते इति कृत्वा ह्रस्वस्य प्रतिकृति तुक् अनेन तुगागमः क्रियते, अवशिष्यते मंत्र कृत, मंत्रकृत् इति शब्दः अनेन निर्मीयते। अस्तु, कथं तद् व्याकरणस्य विषयः। स्वीक्रियते चेत् उत्तमं, नावगम्यते चेत् त्यजामः। तस्य मंत्रकृतः षष्ठी विभक्ति मंत्राणां स्रष्टुः प्रयुक्तुः वा तव मंत्रैः दृष्टं नाम प्रत्यक्षं। यल्लक्षणं यद्लक्ष्यं तन्मात्रभिदन्ति इति दृष्टलक्ष्यभिदः। नाम यद् द्रष्टुम् अर्हते तदेव लक्ष्यं विद्यते कैः, शरैः। तादृशाः शराः मे सन्ति, ते शराः प्रत्यादिश्यन्तः। प्रत्यादिश्यन्तः नाम निराकृताः वर्तन्ते। वयमेव समर्थाः किम् एभिः पिष्टपेशकैः इति। पिष्टपेशन्यायं भवन्तः जानन्ति खलु, अथवा वदामि। पिष्टपेषणं नाम यत् पिष्टं वर्तते, ऑलरेडी इट इज ग्राइंडेड एंड अगेन ग्राइंडिंग इट। पेशन किए हुए पिष्ट को फिर से उसका पेशन करना। आटा पहले से ही आटा है, आटे का फिर से पेशन करना ठीक नहीं रहता है ना। यदि कोई करता है इसको, उसको बोलते पिष्ट पेशन न्याय। एक ही बात फिर से बताना, उसको पिष्ट पेशन न्याय बताने के लिए वाला यूज करते हैं, पिष्ट पेशन न्याय यूज करते हैं। यदि कोई ऑलरेडी मैंने ये विषय कह दिया और उसी विषय को फिर से कोई और रिपीट कर रहा है, सेम थिंग, दैट इज कॉल्ड पिष्टपेशन। ओके, तो यहाँ पिष्टपेशन कैसे हो रहा है, तो बोल रहे हैं आपने पहले से ही उनको मार डाला है और मेरे शर वहां ऊपर जा रहे, वो पिष्टपेशन न्याय के जैसे है। मतलब मरे हुए को मेरे शर मार रहे हैं, ऐसा। ठीक है, इतोपि किमपि
त्वन्मन्त्रसामर्थ्यात् एव अस्माकं नः नाम मम अथवा नः अस्माकं पौरुषं फलति. Whatever we are able to do, that happens because of your samarthya. Ultimately, this is the bhavartha of this mantra. So we'll see this one and we'll stop here. तत्र दैवी आपत् प्रतिकारमाह भवानेव दैवी आपदीनां निवारणम् अपि करोति इति. कथं करोति? हविरावर्जितं होतस्त्वया विधिवदग्निषु वृष्टिर्भवति सस्यानाम् अवग्रह विशोषिणां. कथं दैवी आपद निवारणं भवति तदुच्यते. दैवी आपद का दुर्भिक्षम. अधुना अस्य राज्य दिलीपस्य राज्य दुर्भिक्षम नास्ति. कस्मात्? वृष्टिः यथा समयं भवति, यथा कालं भवति. वृष्टेः कारणं किं? हेतुः कः? जपम् अनु प्रावर्षत्. स्मर्यते उदाहरणं? स्मर्यते खलु? जपः क्रियते यज्ञः. जपम् अनुवर्षतु. हाँ, अनुर्लक्षणे इति सूत्रम्. अस्तु. अत्र तु मया किमर्थम् उक्तं सूत्रं स्मारितं तावदेव. विषयः कः? भवान् यज्ञं करोति, भवान् जपं करोति इति कृत्वा वृष्टिः भवति. वृष्टिः भवति, अतः मम राज्ये दुर्भिक्षं नास्ति. तदेव पश्यामः अन्वयेन. That's a karma pravachan here, right? Japam anuvarshatu. That is what it is not here used. I am just reminding that. That's it. Yeah, but that is karma pravachan here, right? That is karma pravachan. हे होतः होता इत्यस्य संबोधनं. त्वया विधिवत् अग्निषु आवर्जितं हविः स्यात्. अत्र टाइपो वर्तते. हविः अवग्रह विशोषिणां सस्यानां वृष्टिर्भवति. विधिवत् अग्निषु आवर्जितं हविः. You are offering havis regularly, vidhivat, vidhipurvaka, in fire. That's how avagraha vishoshinam sasyanam vrishtihi bhavati iti arthah. Sasyanam krite, kidrushanam sasyanam krite, avagraha vishoshinam, avagraha nama